ध्याये नित्यं गणेशं परमगुणयुतं ध्यानसंस्थं त्रिनेत्रम् एकं देवम् अनेकं परमरुचियुतं देवदेव प्रसन्नं सुन्नाद्दण्डाढ्यगण्डोद्गतमजानमत्ताळजालं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि सकलसुखकरं श्रीगणेशं नमामि। ओम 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 ह्रौं क्रां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वषट्को ओम मम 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 वषट्को षडां ह्रीं क्रों आञ्जनेयाय नमः। ओम आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः साकाराह्रीं क्लीं गणेश्वरो गणाध्यक्षो गणराज्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः साकाराह्रीं क्लीं गणमूर्ते गणपते गणत्रदा गणञ्जयः गणनाथो गणक्रीडो गणदेवो गणाधिपः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट् गणराट् गणगोप्ताङ्गो गणाङ्गो गणदैवतं ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणवन्त गणसुहृत् गणप्रदः गणप्रियसखः संस्कृत गणप्रियसुहृत्सदा। ओम ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणप्रियरतुरन्तं गणप्रीतिवर्धनः गणमण्डलविद्युस्तो गणकेलीपरायणः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणाधिपति गणेशाङ्गणेतो गणोत्यः गणो गणेतो गणशिरो गणोत्तमः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणभीतिप्रभुरो गणभीत्यापारकः गणनाथो गणप्रौढो गणभक्ता गणप्रभुः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणशैलो गणशिरो गणप्राज्ञो गणैकराट् गणात्रिजो गणबाला गणनामजा गणपार्वतपुत्रः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणश्रीकृष्णभक्तो गणप्रभमानसः गणगर्वबलिहर्ता गणो गणनमस्कृतः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणार्चनाङ्गो गणरक्षणकुरुतस्सदा गणजाता गणगुरुणप्रणीतत्रः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणागणपतित्राता गणाधिपतिर्नोत्तरः गणसेतो गणवधू गणकेतो गणाग्रगः। ओम ह्रौं क्षरां क्लीं क्षरौं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः सकलाह्रीं श्रीं गणहेतो गणग्राही गणानुगतारकः गणागणवरप्रदः। ओम ह्रौं क्षरां क्रीं ग्रौं असौं श्रीं ह्रीं ह्रीमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः। ओम ऐं ऐलह्रीं क्लीं असाकाराणीं सौः
सकलायन्त्रीं गणस्तुतो गणप्राणो गणसर्वस्वदायिकः गणबलमूर्तिस्यानुभूति गणेस्तुतः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गणसौभ्यप्रदाता जगन्नाथप्रणासनः गणप्रयतरमाजा गणाभिषेकरसदः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गणवान्भो गणध्यातो गणविदो गणोत्तरः गणपालगणगणगौरवायिकः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलाघ्रीं क्लीं गणगणसन्तुष्टो गणसज्जनगणसदा गणराजो गणश्रीतो गणभयङ्करगणात् ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलाघ्रीं क्लीं गणमुक्तां शक्तिस्य गणसैन्यपुरस्पृहः गुणातीतो गुणत्रयविभागकृत्वा ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गुणाकुरुतिधरो गुणशाली गुणप्रियः गुणपूर्णो गुणामृतो गुणोर्गः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गुणाकुरुतिधरो गुणमण्डितः गुणस्रष्टा गुणेश्वरः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलाघ्रीं श्रीं गुणस्रष्टो जगत्सङ्घो गुणसङ्घो गुणैकराट् गुणप्रविष्टो गुणगो गुणैकप्रतिचराचरः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गुणप्रमणसन्तुष्टो गुणहेरवाङ्गः गुणैकपूर्वो गुणश्रेष्ठो गुणनिष्ठो गुणप्रभुः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं जोगसन्तुष्टो गुणप्रणयवान् गुणप्रकृति गुणवादिनं ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलाघ्रीं गुणप्रणतमानाभ्यो गुणगीतो गुणोत्तरः गुणवान् गुणसम्पन्नो गुणान्वितमानसः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्भौषटां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलाघ्रीं क्लीं गुणसञ्चारचित्रो गुणसत्येन्द्रः गुणगौरो गुणाधारो गुणसम्पदेन्द्रः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गुणाकुरुतिधरो गुणपार्थत्वा गुणप्रजाले गुणैर्गुणागुणवेकुरुत्वा ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलाघ्रीं क्लीं गुणप्रवर्तनः गुणकोणजनो गुणसर्वसंसारतीर्थः ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गुणतत्त्वविद्वा गुणहारे गुणगणसङ्गसदा ॐ ह्रौं ह्रां ह्रीं ह्रौं असौं श्रीं ह्रीं हरिमक्रमकणाय वं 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 वषट्कोटिनां ह्रीं ह्रौं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वत्सकर्णं सौः सकलायन्त्रीं गुणसंस्कृतं सारवृतद्विवेचनः गुणकर्मधरो गौणसुरदयोगुणः ॐ
श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणादिशोगुणलेखनवित्लसः गुणगौरवदाता जागृता गुणप्रदः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणादिशोगुणलेखनवित्लसः गुणहोत्यगुणस्थायी गुणवायु गुणोत्तरः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणचित्रगुणोत्तरः गुणबन्धुगुणप्राज्ञो गुणालयः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणदाता गुणप्राणगुणगोपुराश्रयः गुणयाय गुणगाय गुणपालकः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणगोपुरं गौणो गीर्वाणो गुणगौरवः गुणवत्पुजितगुणोत्प्रीतिदायकः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणोत्कीर्तिकृत्यां गुणोत्तरसौधः गुणोत्तरदुहृत्यं गुणोत्प्रीतिबालकः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणोत्तरसंतुष्टो गुणोत्तरजितस्वः गुणोत्तरगुणप्रियः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणोत्तरसंतुष्टो गुणोत्तरजितस्वः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणोत्तरसंतुष्टो गुणवत्सिद्धदाता जागृतगौरवप्रदः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणोत्तरसंतुष्टो गुणवत्सिद्धदाता सकलनिन्द्रिं ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गुणस्तुतगुणमुच्चप्रलयमुदनिस्वः गजो गणपति गजीर्घटिसारदः ओम ॐ ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गजाच्योगिन्दो गजराजो गजरूपधरो विजित्योद्धरध्वनिः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गजाधीशो गजाधारो गजासुरज्योतिरः गजदन्तो गजकुम्भो गजध्वनिः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं गजमाजोगजश्री विशेषतः गजामजहरुच्यं गजपुष्पप्रदायकः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं सौः सकलनिन्द्रिं ह्रीं गजोत्पत्ति गजप्रदायकः गजमुख्यो गजप्रभो गजरहितः ओम ह्रौं श्रां श्रीं क्रों असौं श्रीं ह्रीं हरिमर्कणमर्कणाय वं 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 वषट्कोषणां ह्रीं क्रों आञ्जनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसद्धरिं
मसाकरणं समूह सकलानिंद्रिं जगयोगजात् चोगचेदोगजात्कुर्णे गजवन्तो गजप्रणवस्य योगज प्रभुः ओम ह्रौं क्षरौं ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरणविकराय ओम बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं जगतो विजयसनो विजयजो विजमुगः गजदन्तरो गजानन्दको गजवेषमुद्गः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरणविकराय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गजच्छन्दो गजान्तरस्थो गजायिगजाजयः गजराट्टस्तो गजगजगजः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरणविकराय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गजतो दैत्यासुरचित्रात्मः ज्ञानाग्नो गणकुशलो गणपतिवेदकः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलाह्रीं क्लीं गणस्रगे गणरसो गणज्ञानपरायणः गानागमाभ्यो गानागो गानप्रमथयतनः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलाह्रीं क्लीं गणपुत्रं गणविद्याविशारदः गणध्ययो गणगम्यो गणज्ञानपरायणः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणभूर्गणशिरस्या गणसाले गणश्रमः गणविद्यानन्दो गणश्रमोल्लासः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणयुक्तो गणभया गणप्रणिवासः गणज्ञाता गणोत्सगमनः पुनः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणोत्सगो गणभुवे गणसिंहो गणोत्सरः गणाङ्गज्ञानभावान् गणमानवान् गणपेश्वरः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलाह्रीं गणवत्प्रयो गणसमुद्रो गणभूषणः गणसिन्धो गणभरो गणप्राणो गणाश्रयः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणैकभूर्गणबुद्धो गणजिष्ठो गणैकतत्त्वा गणवत्तो गणपति गणवत्प्रियः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणान्तरात्मान् गणाढ्यो गणप्रासुसदा गणमया गणधरो गणविद्या विशोधकः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणाहिताग्नो गणेन्द्रो गणेनो गजप्रियः गणाधीशो गणयो गणधर्मदेश्वरः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गणवन्तान् गणभूति गणैकभूतवान् ज्ञानकामको ज्ञानकामकान् विमोहितः ओम ह्रौं क्षरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमर्कणमर्कणाय बम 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 वशकोषणां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसाकरणं समूह सकलानिंद्रिं गुरु गुरु दर्शने गुरुदत्तान्तदर्शनः गुरुस्पदो गुरुब्रह्मणो गुरुप्रियः ओम ह्रौं क्षरां ह्रीं क्लौं असौं
श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां दिव्यां आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुकीर्ति गुरुजोप्रवट्टा गुरुप्रभो गुरुहरणसम्पन्नो गुरुद्रोह पराङ्मुखः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिना आम ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुविद्या गुरुप्राणो गुरुभावलोच्यः गुरुदैत्य प्राणहारो गुरुदैत्यापहारकः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुगर्भरो जप्रो गुरुगर्भः गुरुगौरव दाता गुरुविद्यापहारकः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुसिंधो गुरुप्रदः गुरुभावो गुरुगौर श्री गुरुधर्मत्व ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुपीनां गुरुप्रणीरासः गुरुमुख्यो गुरुकुलस्थायी गुरुगणसदा ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुसुप्तिवेत्ताजागृमानप्रदायकः गुरुधर्मसदामध्यो गुरुधर्मनिकेतनः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुदैत्यो गुरुधेत्रो गुरुसैन्यो गुरुजिते गुरुधर्मात्रेविन्यो गुरुधर्मसुरः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गिरिस्थो गुरुसुप्तावसुनो गुरुपूजितः गुरुधर्माधरो गुरुधर्माधारो गदामः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुशास्त्रविचारगुरुशास्त्रपुरुषोत्तमः गुरुशास्त्राभ्यर्यो गुरुशास्त्रालयः सदा ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुतन्त्रो गुरुप्राज्ञो गुरुवो गुरुदैवतं गुरुविक्रम संचारो गुरो गुरुविक्रमः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरुश्री गुरुनामाप्रायच्य निर्वारकः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुसुप्तावसुनो गुरुश्रद्धा परमपूर्वार्मितावतं समुद्ध्वा ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुप्रसन्नमूर्तिश्च गुरुशापविमोचकः गुरुकान्तिकर्मयो गुरुशासनपालकः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुतन्त्रो गुरुप्राज्ञो गुरुवो गुरुदैवतं गुरुविक्रम संचारो गुरो गुरुविक्रमः ओम ह्रौं ह्रां ह्रीं क्लीं हसौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं क्लीं आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं हस्ताकलिं सौः सकलारिं क्लीं गुरुक्रमो गुरुप्रेष्ठो गुरुभाकर्णकनकः
गुरुगत्यं संपन्नो ब्रह्मांडो गुरुगत्यः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं क्लीं गुरुक्रमो गुरुप्रेस्तो कृपा खण्डकण्डकः गुरुगत्यं संपन्नो ब्रह्मांडो गुरुगत्यः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गुरुपुत्रप्रेस्तो गुरुपुत्रव्यामः गुरुपुत्रवरत्रदा गुरुपुत्रवरप्रदः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गुरुपुत्रार्थसमः गुरुपुत्रप्रणदाता गुरुपुत्रपरायणः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गुरुविज्ञानो गुरुवाणवरप्रदः गुरुवाणप्रसादकः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गुरुवाणप्रियो गुरुवाणगौरवर्धनः गुरुवाणप्रसादा गुरुवाणसहस्रः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं क्लीं गुरुवाणप्रभो गुरुवाणगौरवर्धनः गौरीते समर्पणो गौरी हृदयवरः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं क्लीं गौरीस्करदयो गौरी मनोवाञ्छितसिद्धिकृत्वा गौरव गौरगुण गौरप्रकाशो गौरवेदः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गौरीसुन्दरो गौरीविपुत्रो गदाधरः गौरीवरप्रदो गौरीप्रणयो गौरसत्यवहे ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गौरीगणेश्वरो गौरीप्रभो गौरवावसः गौरात्मा गौरकीर्तिश्च गौरभावो गणेशतत्त्वो ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गौतमेनाथो गौतमे कराणवल्लभः गौतमाभीष्टवृतो गौतमाभयदायकः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रौं ये ओम ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गौतमप्रणयप्रभो गौतमात्रभूतः गौतमीतीर्थसञ्चारी गौतमीतीर्थनायकः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गौतमात्पुत्रो गौतमाजनार्दनः गोपदे गोत्रो गोपालप्रियदर्शनः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गोपालगोगुणाधीशो गोगस्मरणवर्तनः गोसहस्रो गोपरो गोपवे सुखापः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं गोवर्धनो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवृद्धिकृतो ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 भटकोटनां ह्रीं क्लौं आंजनेयाय नमः ओम ऐं ऐं ह्रीं क्लीं वसखं सौः सकलं ह्रीं भूमि गोगोत्रदा गोसंतापरिवर्तनः गोत्रो गोस्तात्रयो गोत्रे गोकुलवर्धनः ओम ह्रौं चरां ह्रीं क्लौं असौं श्रीं ह्रीं हरिमकरमकराय
बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं वस्तुयो वस्तामयुक्तः बोलो भगवत्ता गोस्वाहा ओम ह्रौं ह्रां ह्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गणपतिर्गो गोदत्तपुमैप्रियः गोत्रं गोत्रपति गोत्रप्रभु गोत्रव्यासः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रप्रभु गोत्रांशनः गोत्रकारो गोत्रप्रभु गोत्रदैवम् ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रविद्या क्रमचा गोत्री गोत्रप्रवर्धः गोत्रसेतु गोत्रहेतु गोत्रहेतु गणक्रमः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रस्थानको गोत्रपति गोत्रे सुपूजितः गोत्रभिः गोत्रभिदाता गोत्रभिः वरदायकः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रभिः पूजितो गोत्रभिः चतुर्भुजः गोत्रभिः दारिद्र्यं गोत्रभिः गोत्रपालकः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रभिः यतो गोत्रभिः द्रविडः गोत्रभिः दाता गोत्रभिः प्रणेशः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रभिः नित्ता गोत्रभिः आनन्ददायकः गोत्रभिः गोत्रभिः संजनायकः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं गोत्रापुत्रो प्रियः ग्रन्थाभ्यो ग्रन्थकुलग्रन्थग्रन्थादिग्रन्थविनः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं ग्रन्थादिग्रन्थो ग्रन्थश्रवणलोलभः ग्रन्थादित्यो ग्रन्थप्रियो ग्रन्थार्थतत्त्ववित्तो ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं ग्रन्थसंस्कृतिः ग्रन्थोक्ताग्रहाकरणे ग्रन्थकीर्तनो ग्रन्थादिपूजितः ओम ह्रौं ह्रां श्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं ग्रंथ आरंभस्तुतो ग्रंथग्राहे ग्रंथार्थवर्धको ग्रंथकुलग्रंथविज्ञानो ग्रंथसुन्दरपुष्पनिधः ओम ह्रौं ह्रां ह्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं ग्रन्थकुलपूजितो ग्रन्थो ग्रन्थपारायणः ग्रन्थसुसेवितः स्वाहा ओम ह्रौं ह्रां ह्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं सकलं श्रीं ग्रन्थकुलतो गाता ग्रन्थकुलतो ग्रन्थानुगतो ग्रन्थानुगो ग्रन्थानुगतायकः ओम ह्रौं ह्रां ह्रीं ह्रूं असौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिकां ह्रीं आंजनेयाय नमः ओम ऐं ह्रीं क्लीं वषट्कर्णीं
सकल श्री ग्रंथां धर्मा ग्रंथां समुद्र निरंतर सौदा निरंतर पारंगो ग्रंथग्रह ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरि मकरमकराया ओम बम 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 वशकोटां निक्रम हरि वा बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं ऐं श्रीं मस्ताचरणो सकल श्रीं ग्रंथ भूमि सहस्रेष्टो ग्रहीतो ग्रहस्त्रिया निरंतकारो ग्रंथकारो ग्रंथ प्रसारकः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय ओम बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं ऐं क्लीं मस्ताचरणो सकल ह्रीं ग्रंथ श्रवज्ञो ग्रंथान् ग्रंथ प्रववारकः ग्रंथ प्रवण सर्वान् ग्रंथ प्रणीतः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय ओम बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं ऐं क्लीं मस्ताचरणो सकल ह्रीं गीतं गीतनो गीतकीर्ति गीतसारः गीतो प्रयासो गीत प्रणयो गीत संतुरः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय ओम बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गीतवसुनो गीतात्मा गीतनो गीतस्वः गीताश्रियो गीतयोगसत्कार तत्त्वविदः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गीतसंगीतसंगीतसंगीतसंग्रह गीतार्थज्ञो गीतातत्त्वं गीतातत्त्वं गीताश्रयः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गीता सारोद गीत उद्गीत विज्ञानसरः गीता सिद्धो गीतेनो गीता वेदसंसरः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गीत उद्गीत उद्गीत प्रचोदयासः गीतवाक्यो गीतप्रभो गीतसत्त्वार्थविद्धो ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गीतो गीतवेद्यो गीता प्रवचनः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गीतो गतरूपो गतोत्तरः गतासुरज्ञानवृक्षयोगः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गतार्थविजेतुतः गतदुष्टविजेतुतः अहंकारविकारगोत्तरगोगतायितः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं विघ्नोपदवा योगदायकधर्वारकः गतयोगदोषोगतेपरः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गतधर्विकारलोकविजयः गतगमितो पुष्टोगतगतगमकः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 ऐं ओम बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गतैर्गतैर्गतमानगतसमः गतक्रोधोगतग्लानि ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वशकोटां निक्रम आंजनेयाय नमः ओम ऐं क्लीं मस्ताचरणो सकल श्रीं गतभवभूतार्थसंशयः गयासुरकृत्यत्र गयासुरः वरप्रदः ओम ह्रौं ह्रां श्रीं ह्रौं असौं श्रीं ह्रीं हरिमकरमकराय
Om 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 Vashakotnam Nikrom Andriyaya Namaha Om Em Rim Lim Masa Dharan Sumuha Musakalarim Rim Gaya Vaso Gaya Madho Gaya Papi Namaskutaha Gaya Pindam Radhyato Gaya Yatra Palapradaha Om Rom Tram Tibrim Rom Vasom Sri Rim Rimakramaknaya Om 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 Vashakotnam Nikrom Andriyaya Namaha Om Em Rim Lim Masa Dharan Sumuha Sakalarim Trim Gaya Mujo Gaya Kshetram Gaya Kshetra Nivasa Kurtva Gaya Vapsuto Gaya Madhur Rasasana Om Ro Ram Trim Rom Asom Trim Rim Arimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Vam Em Rim Lim Masa Dharan Sumuha Sakalarim Trim Gaya Go Gaya Koro Gaya Kes Kamapradaha Gaya Pradiyokata Gaya Bhairayika Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Lim Masa Dharan Sumuha Sakalarim Trim Gaya Pramasvanto Gaya Pramasana Gaya Go Gaya Go Karmikna Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Lim Masa Dharan Sumuha Sakalarim Trim Gaya Gaya Keso Gaya Karantara Sinchana Gaya Prika Sasu Gaya Karmikna Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Gaya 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 Tattva Gaya Trasa Kramma Kramma Prabhesika Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Gada Gada Gokada Ganga Jalonga Gada Apakana Gada Prikyo Gadamaya Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Gada Putir Singyo Gokada Gada Gada Sabyo Gada Yusaka Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Om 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Gada Prato Gada Vyamaha Gandadhara Guru Gandadhara Jalapatra Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Gangadhara Sudo Gangadhara Jyotisya Gangadhara Yo Gangadhara Gangam Sundara Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Gangadhara Suswatitro Gangadhariya Gangadhara Pranivan Gangadhari Vihara Kurtva Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Ganga Priyo Ganga Garba Karan Prasada Nandamana Samam Sumama Lekeni Kurtva Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Ganga Sarvam Gokandar Prabhupada Nando Gandhara Gandhara Prabhupada Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Ganga Yogandhara Prabhupada Sakalarim Yogakaro Gandhara Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha Sakalarim Trim Ganga Yogandhara Gandhara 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 Om Rom Tram Trim Rom Asom Trim Rim Narimakramikraya Vam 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 Vashakotnam Nikram Anjaya Namaha Om Em Rim Masa Dharan Sumuha
सकलानि त्रिमिन्द्रवगर्भसिद्धागन्धर्वतपः गन्धर्वब्रह्मस्वन्तो गन्धर्वगणसंस्तुतः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 पशटोष्णां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि त्रिमिन्द्रभरार्चितपदाभ्योगिन्द्रविहारः गन्धर्वामयदस्सुगन्धर्वपरिवारकः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 पशटोष्णां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि त्रिमिन्द्रवगर्भसिद्धागन्धर्वप्रणयोत्सुकः गन्धर्वकाणत्रवणप्रणये जलपुञ्जः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि त्रिमिन्द्रवक्त्राणसमुद्धो गन्धर्वसमर्चमः गन्धर्वतीव्राराध्यो गानं गारुडस्वरः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि त्रिमिन्द्रवगर्भसिद्धागन्धर्वप्रणयोत्सुकः गच्छराजो गच्छसो गच्छराजनमस्कृतः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गच्छ प्रियो गच्छ गुरु गच्छत्राण गुरुतोत्तमः गच्छ प्रभो गच्छ प्रियो गुरुतोत्तमः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमर्कटमर्कटाय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गच्छेदुर्गच्छमर्यादाप्रतिपालकः गच्छराता गच्छभर्ता गच्छं जागृणोर्गुरुः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं ह्रीं हरिमर्कटमर्कटाय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि त्रिमिन्द्रवगर्भसिद्धागन्धर्वप्रणयोत्सुकः गीर्वाणगच्छतो गीर्वाणो गणसेवितः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गीर्वाणप्रदाता गीर्वाणभेदान्तकृत्वा गीर्वाणसंहितो गीर्वाणानामसूत्रः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गीर्वाणगुप्तो गीर्वाणनिवृत्तो गीर्वाणाभ्यवृत्तिं गीर्वाणवरदायकः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गीर्वाणशरणं गीतानं गीर्वाणसुन्दरः गीर्वाणप्राणभक्ता गीर्वाणानैकरक्षणः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गुह्याप्रचोदनमुक्तो गीर्वाणमुक्तः गीर्वाणप्रियप्रयत्नता गीर्मोत्रागतायुतः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गीर्वाणसहितो गीर्वाणप्रचोदनान् गीर्वाणगोत्रप्रभो गीर्वाणवरदायकः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गीर्वाणप्रियता गीर्वाणकवसरोद्धो गीर्वाणसम्पत्ति गीर्वाणविश्रामः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि गीर्वाणप्रणयुक्ता ग्रहणोत्सवमानसः गीर्वाणसंहिता गीर्वाणो गुरुपूजितः ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ॐ ऐं ऐं ह्रीं क्लीं वसद्धरिंसौः सकलानि ग्रहो ग्रहप्रणासनः ग्रहस्थो ग्रहाध्यक्षो गृहेश्व ग्रहदैवतं ॐ ह्रौं ह्रां ह्रीं ह्रौं ह्सौं श्रीं ह्रीं हरिमक्रमकराय बम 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 बम
वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं क्लीं वसकर्णीं सौः सकलरीं क्लीं ग्रहा प्रवृत्ता च गृहे सानुगृहे स्वः ग्रहावत्याग्रवत्ताग्रवत्ताग्रोत्कणः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं ग्रहगतिगणो ग्रन्थमण्डिता ग्रहवन्दितः कवि कविस्तरो कवि कविशो कविर्भः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गवां प्रियो गवां नाथो कवि सानो गवां पतिः कविप्रियो गवां वक्ता कवि सम्पत्ति साधकः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गविरक्षणसम्पत्तो गवां प्रियरक्षणात् कवि गर्वरा गोदा गोप्रदा गोदे प्रदः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गजायुधपुरोगजो गण्डोत्तरसुतानां ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गुडगुडप्रियो गुडो गुडक्तारो गुडासनः गुडकेशो गुडकेश सहायो गुडलड्डु भुक्वा ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गुडभो गुडभो गुण्यो गुडकेश वरप्रदः गुडकेशाच्युतो गुडकेश सकसदा ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गदाधराच्युतो गदाधरवरप्रदः गदायुधो गदापाणि गदिविंसारदः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं ह्रीं आञ्जनेयाय नमः गदागतपद्मोदगर्भप्रणासनः गदगतवडित्रादागतरामरक्षणकः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गुहो गुहा गजो गुप्तो गुहा साई गुहाशया गुह प्रीतिकरो गूढो गुडगुहो गुणैकदृक्को ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गीतप्रियगिरिसरो गीतदेवी गीतसुत्रणः गीतदेवी गीतप्रियोगी योगात्मा गोष्प्रियङ्करः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गीतभूमि गिरिसज्ञातो गिरिप्रसन्नो गिरीश्वरः गिरीशो गिरीसाई गिरिराजसुकामः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गिरिराजाच्युतो गिरिराजनमस्कृतः गिरिराजभावस्तो गिरिराजा भयप्रदः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गिरिराजेश्वरो गिरिराजप्रवर्गः गिरिराजसुतासुरो गिरिराजयप्रदः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गिरिवरजोनस्थायि गिरिवरचरसदा गर्गो गर्गप्रियो गर्गदेवो गर्गनमस्कृतः ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं हरिमकरमकराय बम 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 वषट्कोटिनां ह्रीं आञ्जनेयाय नमः ओम ऐं क्लीं वसकर्णीं सौः सकलरीं क्लीं गर्गविधरो गर्गवडो गर्गसंस्थः गर्गेन्द्रसंहात्मा गर्गानुगर्गसदा ओम ह्रौं क्षरां क्लीं ग्लौं असौं श्रीं ह्रीं
हरिमत्कड़मत्कड़ाय नुवं वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं क्लीं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं कर्कप्रयोगकवान् प्रदोगर्कारकः गर्कवर्कवरत्रादा कर्कसिद्धिप्रदायिकः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं क्लीं क्लीं वसकर्णं सौः सकलरीं क्लीं कर्कग्लानिहरं कर्कब्रह्मोदरः गर्गाचार्योगकुमणि गर्गसम्मानवदनः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं वीरवृत्राख्यो घृतानि सर्वतो गणको गणकस्राभ्यो गणकप्रणयोत्सकः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय नुवं वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं गणकप्रणस्वन्तो गणको घृतागमः गज्जन्नित्यमयोगज्जविद्या विशारदः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं जगदग्रमाणको गलदज्जगन्मदः गलत्पुष्टधानतो गलत्पुष्टसुखप्रदः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं श्रीं गम्भीरनाभिगम्भीरस्वरो गम्भीरलोचनः गम्भीरलोचनः गम्भीरलोचनो गम्भीर गदिशोमः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं गर्भप्रदो गर्भो गर्भावधिवार्कः गर्गाङ्गं समनां सोगर्भो गर्भसो गुरुत्व ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं गर्भपुत्रादा गर्भपुष्टगलसदा गर्भादेवयोगपाविधिवार्कः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं गर्भधारणसुन्दरोत्तोषः गर्भगौरव साधनं साधनं गर्भकर्तृ ओम ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम ऐं ह्रीं क्लीं वसकर्णं सौः सकलरीं क्लीं हरियाङ्गं गर्गसन्तां सर्वो गुरुराज सुपुत्रः ओम ह्रौं ह्रां ह्रीं क्लीं वसौं श्रीं ह्रीं हरिमत्कड़मत्कड़ाय वं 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 वषट्कोटितां दैवम् आञ्जनेयाय नमः ओम नमो भगवते नमो गणपते नमो ब्रह्मणे नमस्ते स्वरमोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः हरदमूर्तये नमो नमः